హరి ఓం హరియణీయము డబ్బై ఐదవ దశకము కంసవధ ప్రో క్షితిపతివచసూర్య ప్రత సం క్షితిపతివచస प्रस्तुते मल्लतूर्ये सङ्घे राज्ञां च मञ्च गते नन्दगोपेऽपि हर्म्यम् सङ्घे राज्ञां च मञ्च नभिययुषि नन्दगोपेऽपि नन्दगोपेऽपि हर्म्यं, हर्म्यं।, <स्तुत्त> हर्म्यं। कंसे सौधाधिरूढे त्वमपि सः बलः सानुगश्चारुवेशो कंसे सौधाधिरूढे त्वमपि सः बलः सानुगश्चारुवेशो रङ्गद्वारं गतो भूः कुपितकुवलया पीडनागावलीढं रङ्गद्वारं गतो भू कुपितकुवलया पीडना गावलीडं कुवलया पीड कुवलया पीड नागा वलीढवलीढं प्रातः भोज श्रितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्घे राज्ञां च मं चानिययुषि गते नन्दगोपेऽपि करण्यं कंसे सौधाधिरूढे त्वमपि सह बलस्सानुगश्चार्वेशो रङ्गद्वारं गतो भूः पिडनागापलीठं पापिष्ठापेहि मार्गद्रुतमिति वचसा निष्ठुर क्रुद्धबुद्धेः पापिष्ठा पेहि वचसा निष्ठुर क्रुद्धबुद्धेः अम्बष्ठस्य प्रणोदादधिकजवजुषा हस्तिना गृह्यमाणः अम्बष्टस्य प्रणोदादधिकजवजुषा हस्तिना गृह्य गृह्यमानः केळिमुक्तो धगोपी कुचकलशिरस्पर्धिनं कुम्भमस्य केळिमुक् को ोधो गो गोपीकुचकलशचिरस्पर्दिनं कुम्भमस्य व्याहत्याली ली यथास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासी व्याहत्या लीलयद दा लीयदास्त्वं चरणभुवि पुनर्निर्गतो ल्गुहासि पापिष्ठा बेहि मार्गाद् मृतमिति वचसा निष्ठुर अम्बष्टस्य प्रणोदादधिक जवजुषा हस्तिना गृह्यमाणः केळिमुक्तो गोपी कुचकलशचिरस्पर्धिनं कुम्भमस्य व्यात्याली यथास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रम् हस्तप्राप्यो व्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रं भूमौ पुनरभिपततस्तस्य दन्तं सजीवं भूमौ <Sans> पुनरभिपततस्तस्य दन्तं सजीवं मूलादुन्मूल्य तन्मूलग महितमहामौक्तिकान्यात्ममित्रे मूलादुन्मूल्य तन्मूलग महितमहामौक्तिकान्यात्मा मित्रे प्रादास्त्वं हारमेभिर्ललितं विरचितं राधिकायै दिशेति प्रादास्त्वं हारमेभिर्ललित विरचितं राधिकायै दिशेति हस्त ప్రాప్యోప్యగమ్యోటి మునిజన సేవ ధావన్ గజేంద్రం హస్త కలిపి చెప్దామండి హస్త ప్రాప్యోప్యగమ్యో ఝటి మునిజన సేవధావన్ గజేంద్రం क्रीडन्नापत्य भूमौ पुनरभिपततस्तस्य दन्तं सजीवम् मौलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे प्रादास्वयं हारमेभिर्ललितविरचितम् यै सेति गृह्णानं दन्तमंसे युतमदहलिना रङ्गमं गाविसन्तं गृह्णानं से युतमधहलिना रङ्गमङ्गाविशन्तं त्वां मङ्गल्याङ्गभङ्गी रभसहृत मनोलोचना वीक्ष्य लोकाः त्वां मङ्गल्यां भङ्गी रभसहृत लो वीक्ष्य लोकाः हंहो धन्योनुनन्दो नहि नहि पशुपालाङ्गना नो यशोद अंहो धन्यो नुनन्दो नहि नहि पशुपाला पशुपालना नो यशोद नो नो धन्ये क्षणाः स्मस्तृजगति वयमेवेति सर्वे शशंसुः नो नो धन्ये धन्ये क्षणाः स्मृस्ति जगति वयमे वेति सर्वे सशंसुः गृह्णानं दन्तमं सेयुजतमथलिनारङ्गमङ्गाभिषन्तम् मङ्गल्याङ्गभङ्गी रभसकृतमनो लोचनां वीक्ष्य लोकाः अंहो धन्योनु नन्दो नयि नहि पशुपालाङ्गनानो यशोदा नो नो धन्ये क्षणाः मस्त्रि जगति वयमे वेति सर्वे शंसुः पूर्णं ब्रह्मैव साक्षान्निरवधि परमानन्दसान्द्रप्रकाशं पूर्णं ब्रह्मैव साक्षान्निरवधि परमा नन्दसान्द्रप्रकाशं गोपेषु त्वं यलासीर्न खलु बहुजनैस्तावदा वेदितो भूः गोपेषु त्वं व्यलासीर्न खलु बहुजनैस्तावदा वेदितोभूः दृष्ट्वा थत्वां तदेदम् प्रथममुपगते पुण्यकाले जनौघाः दृष्ट्वा धं धं त्वां तदेदं तदेदं प्रथममुपगते पुण्यकाले जनौघः पूर्णानन्दाभिपा सरसमभिजगुस्त्वत्कृतानि स्मृतानि पूर्णानन्दवि पापा सरसमभिजगुस्त्वत्कृतानि स्मृतानि पूर्णं ब्रह्मैव साक्षानिरवधि परमानन्दसान्द्रप्रकाशम् गोपेषु त्वं व्यलाशीर्ण खलु बहुजनैस्तावदा वेदितो भूः दृष्ट्वा हन्त्वा तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दपा सरसमभि भी जगुस्ततानि स्मृतानि चाणोरो मल्लवीरस्तदनु नृपगिरमुष्टिको मुष्टिशाली चाणूरो मल्लवीरस्तदनु नृपगिरमुष्टिको मुष्टिशाली <laughs> त्वां रामं चाभिपेदे झट जट झटिति मिथो मुष्टिपातातिरुक्षं त्वां रामं चाभिपेदे झटिति जट मिथो मिथो मुष्टिपाताधिरुक्षम् उत्पाता तत्र चित्रम् उत्पात पातनाकर्षण विविधरणा न्यासतां तत्र चित्रं मृत्योः प्रागेव मल्लप्रभुरगमदयं भूरिसो बन्धमोक्षान् मृत्योः प्रागेव मल्लप्रभुरगमदयम् भूरिसो बन्धं क्षान्नं चाणोरो मल्लवीरस्तदनु मुष्टिको मुष्टिशाली त्वां रामं चाभिपेदेत् झटिति मिथो मुष्टिपातादिक्षम् उत्पाता पातनाकर्षण न्यासतां तत्र मृत्यो प्रागेव मल्लप्रभुरगमदयं भूरिसो बन्धमोषान् हाधिक् कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ हादिक् कष्ट हादिक् कष्टकुमारौ कष्टं कुमारौ कष्टं कुमारौ सुललित सुललित वपुषा मल्लवीरौ कठोरौ सुललितवपुषौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजा मस्त्वरितमिति न द्रक्ष्यामो व्रजा जने भाषमाणे तदानीं जने भाषमाणे तदानीं चानूरं तं करोत् चाणूरं तं करोब्रा मणविगळदसुं शोधया मासिधोर्व्यां शोधया मासि धोर्व्यां पिष्टो भून्मुष्टिकोऽपि पिष्टो भून्मुष्टिकोऽपि ध्रुता माथा लिना नष्टशिष्टैर्दधावे द्रुतमध हलिना नष्टशिष्टैर्द्र धावे हादिकष्ट कुमारौ हार्दि कुमारौ सुललितवपुष मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्त्वरिदमिति जने भाषमाणे तदानीं चाणूरं तं करोत् ब्राह्मणविगलदसुं पोथयामासिदोर्व्यां पिष्टो भून्मुष्टिकोऽपि द्रुतमथ हलिना नष्टशिष्टै ना, ना स धावे कंसः संवार्य तूर्यम् कंसः संवार्य तूर्यम् खलमतिरविदन् कार्यमार्यान् पितॄं खलमतिरविदन् कार्यमार्यान् पितृं स्थान् अहं तु व्याप्तमूर्ते स्तव च आहुं आहं तु व्याप्तमूर्तेस्तव च समशिषद् दूरमुत्सारणाय समशिषद् दूरमुत्सारणाय पृष्टो दुष्टोक्तिभिस्त्वम् रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चमञ्चदं मंचा चत् गरुड इव गिरिं मञ्चमञ्चदं चत् खड्गव्या च खड्गव्या ग्रहमपि च हठात् प्राग्रही रौग्रसेनिं हठात् प्राग्रही रौग्रसेविं सेनिं सेनिं कं तं वार्यतूर्यं खलमतिरविदन् कार्यमार्यान् पिदृस्तान् आहन्तुं व्याप्तमूर्ते स्तव च समशिषत् दूरमुस्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चमञ्चदं चत् खड्गव्यावल्गदुस्सङ्ग्रहमपि च हठात् ौग्रेनिश्रेणिं सद्यो निष्पिष्टसन्धिं सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् भुवि नरपतिमा स्पौत्य तस्योपरिष्टात् नरपतिमा पात्य नरपतिमापात्य तस्य परिष्ठात् त्वय्यापात्ये तदैव त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं किं ब्रूमस्तदानीं किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा सभेजे सततमपि भिया त्वद्गतात्म सभेजे सायुज्यं त्वद्वधोत्था सायुज्यं त्वद्वधोत्था परम परमियं वासनाकालनेमेः परमपरमियं वासना कालनेमिः सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव वदुपरिपतिता नागीनां पुष्पवृष्टिः किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्वतात्मान भेजे सायुज्यं त्वद्वधोत्था परमपरमियं वासना कालनेमे। तद्भ्रातॄ नष्ट पिष्ट्वा तद्भ्रातॄ नष्ट पिष्ट्वा द्रुतमथपितरौ पन्नमन्नुग्रसेनं ध्रुतमथपितरौ सन्नमन्नुग्रसेनं श्रुत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदनैः कृत्वा राजानमुच्चैर्य दुकुलमखिलं मोदयन् कामदनैः भक्तानामुत्तमं चोद्धव मम रघुरो राप्तनीतिं सखायं भक्तानामुत्तमं चोद्धव मम रघुरो रास्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धिमे सर्वरोगान् पवनपुरपते रुन्धिमे सर्वरोगान् तद्भ्रातृनष्ट पिष्ट्वा द्रुतमथ पितरौ सन्नमन्नुग्रसेनं श्रुत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् मोदयन कामदानैः भक्तानामुत्तमं चोद्धवमरगुरो राष्ट्रनीतिं सखायम् పవనపురపతే కంసవాను డబ్బది ఐదో దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮಿ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಓಂ ಹರಿ ಓಂ